नमस्कारः प्रियमित्राणि मणिका इति संस्कृत अभ्यास पुस्तकस्य अनुशिक्षणे स्वागतम्। अद्य वयं दशमम् अभ्यासं पठामः। अस्मिन् अभ्यासे विधिलिङ्गलकारः इति विषयं पठामः। अस्य अभ्यासस्य प्रथमः भागः अधुना पठ्यते। गत अभ्यासे वयं लोट्लकारस्य विषये पठितवन्तः। यथा लोट्लकारस्य बहुषु अर्थेषु प्रयोगः भवति, तथैव विधिलिङ्गलकारस्य अपि बहुषु अर्थेषु प्रयोगः भवति। केषु केषु अर्थेषु विधिलिङ्गलकारस्य प्रयोगः भवति इति अस्मिन् अभ्यासे अस्माभिः पठनीयम् अस्ति। तत्र प्रथमः नियमः अस्ति संभावनायां विधिलिङ् इति। अर्थात् यत्र संभावना भवति तत्र विधिलिङ्गलकारस्य प्रयोगः भवति। मनसि प्रश्नः आयाति यत् संभावना का भवति इति। यतः संभावनां यदा सम्यक्तया जानीमः तदा एव विधिलिङ्गलकारस्य अपि प्रयोगं कर्तुं शक्नुमः। संभावनायाः विषये अपि वयं ज्ञानं प्राप्स्यामः, परन्तु ततः पूर्वम् एतानि कानिचन वाक्यानि ध्यानेन पठन्तु। सम्भवतः अद्य वृष्टिः भवेत्। सम्भवतः अहं विदेशं गच्छेयम्। कदाचित् आचार्यः विद्यालयं न आगच्छेत्। यदि गुरुः इच्छेत् तर्हि अहं छात्रावासे वसेयम्। एतेषु वाक्येषु कथं संभावना भवति इति पश्यामः। प्रथमं वाक्यम् अस्ति सम्भवतः अद्य वृष्टिः भवेत्। वाक्यं पठित्वा वयं जानीमः यत् अद्य वृष्टिः भवितुम् अर्हति। यद्यपि वृष्टिः न जाता अस्ति, परन्तु वृष्टेः संभावना अस्ति। आकाशे वयं मेघान् दृष्टवन्तः, अतः वदामः यत् अद्य वृष्टेः संभावना अस्ति। अर्थात् अद्य वृष्टिः भवितुम् अर्हति। एताम् एव संभावनां वक्तुं वयं यस्य लकारस्य प्रयोगं कुर्मः सः लकारः विधिलिङ्गलकारः भवति। यथा सम्भवतः अद्य वृष्टिः भवेत् इत्यस्मिन् वाक्ये भवेत् इति क्रियापदम् अस्ति। एतत् क्रियापदं विधिलिङ्गलकारे भवति। एतस्य लकारस्य अन्यानि क्रियापदानि एवं भवन्ति। भवेत्, भवेताम्, भवेयुः इति प्रथमपुरुषः। मध्यमपुरुषः भवति भवेः, भवेतं, भवेत इति। भवेयं, भवेव, भवेम इति च उत्तमपुरुषः भवति। द्वितीयं वाक्यम् एवं भवति सम्भवतः अहं विदेशं गच्छेयम्। अस्मिन् वाक्ये कुत्र गमनस्य संभावना अस्ति? उत्तमम्, विदेशं प्रति गमनस्य संभावना अस्ति। अतः गमनस्य एतां संभावनां वक्तुं वयं विधिलिङ्गलकारस्य प्रयोगं कुर्मः। यथा सम्भवतः अहं विदेशं गच्छेयम् इति वाक्ये गमनस्य संभावनायाः अर्थे गच्छेयम् इति विधिलिङ्गलकारस्य क्रियापदं प्रयुक्तम् अस्ति। गच्छेयम् इत्यत्र कः धातुः, कः पुरुषः, किं च वचनम् अस्ति तदपि जानीमः, परन्तु ततः पूर्वं गम् इति धातोः विधिलिङ्गलकारस्य सर्वाणि क्रियापदानि पश्यामः। तत्र प्रथमपुरुषे गच्छेत्, गच्छेताम्,
गच्छेयुः इति। मध्यमपुरुषे गच्छेः गच्छेतं गच्छेत इति। उत्तमपुरुषे च गच्छेयं गच्छेव गच्छेम इति एतानि क्रियापदानि भवन्ति। अधुना वदन्तु, गच्छेयम् इत्यत्र कः पुरुषः किं च वचनम् अस्ति? सम्यक्, गच्छेयम् इति गम् इति धातोः उत्तमपुरुषे एकवचने भवति। एवमेव अग्रिमे वाक्ये अपि विचारयामः। कदाचित् आचार्यः विद्यालयं न आगच्छेत् इत्यस्मिन् वाक्ये आचार्यस्य विद्यालयं प्रति आगमनस्य संभावना नास्ति। एतां संभावनां वक्तुं वयं विधिलिङ्लकारस्य प्रयोगं कुर्मः। कदाचित् आचार्यः विद्यालयं नागच्छेत् इत्येतस्मिन् वाक्ये आगच्छेत् इति विधिलिङ्लकारस्य क्रियापदम् अस्ति। अत्र आ इति उपसर्गपूर्वकः गम् इति धातुः अस्ति। गम् इति धातोः क्रियापदानां विषये वयं पूर्वं ज्ञातवन्तः। अधुना आ इति उपसर्गं योजयित्वा गम् इति धातोः रूपाणि वदन्तु। उत्तमम्। तत्र प्रथमपुरुषे आगच्छेत् आगच्छेताम् आगच्छेयुः इति। मध्यमपुरुषे आगच्छेः आगच्छेतम् आगच्छेत इति। उत्तमपुरुषे च आगच्छेयम् आगच्छेव आगच्छेम इति एतानि क्रियापदानि भवन्ति। अधुना वदन्तु, आगच्छेत् इत्यत्र कः पुरुषः किं च वचनम् अस्ति? सम्यक्, आगच्छेत् इति गम् धातोः प्रथमपुरुषे एकवचने भवति। ततः अग्रिमं वाक्यं वयं पठितवन्तः यत् यदि गुरुः इच्छेत् तर्हि अहं छात्रावासे वसेयम्। अस्मिन् वाक्ये वयं पश्यामः यत् संभावना द्वयम् अस्ति। प्रथमा संभावना अत्र गुरोः इच्छा अस्ति। द्वितीया संभावना छात्रावासे वासः इति अस्ति। अतः एताम् एव संभावनां वक्तुं वयं विधिलिङ्लकारस्य प्रयोगं कुर्मः। यथा यदि गुरुः इच्छेत् इति। इच्छेत् इत्यत्र इष इति धातुः भवति। एतस्य धातोः विधिलिङ्लकारे अन्यानि क्रियापदानि एवं भवन्ति। प्रथमपुरुषे इच्छेत् इच्छेताम् इच्छेयुः इति। मध्यमपुरुषे इच्छेः इच्छेतम् इच्छेत इति। उत्तमपुरुषे च इच्छेयम् इच्छेव इच्छेम इति रूपाणि भवन्ति। इदानीं वाक्यस्य अग्रिमं भागं पश्यामः। तर्हि छात्रावासे वसेयम् इति। अत्र स्पष्टम् अस्ति यत् छात्रावासे वासस्य अपि संभावना अस्ति। अतः छात्रावासे वासस्य संभावनां वक्तुं वयं विधिलिङ्लकारस्य प्रयोगं कुर्मः। यथा छात्रावासे वसेयम् इति। वसेयम् इति वस इति धातोः विधिलिङ्लकारस्य क्रियापदं भवति। वस इति धातोः अन्यानि क्रियापदानि एवं भवन्ति। प्रथमपुरुषे वसेत् वसेताम् वसेयुः इति। मध्यमपुरुषे वसेः वसेतम् वसेत इति। उत्तमपुरुषे च
वसेयं, वसेव, वसेम इति रूपाणि भवन्ति। अधुना अधोलिखितेषु वाक्येषु रिक्तस्थानानां पूर्तिं कुर्वन्तु। रिक्तस्थाने यानि क्रियापदानि पूरणीयानि तानि अपि अत्र दत्तानि सन्ति। भवन्तः यथोचितं पदं स्वीकृत्य रिक्तस्थाने पूरयन्तु। तानि पदानि सन्ति गच्छेम, आनयेत्, भवेत्, नयेत्, कुर्युः इति। प्रथमं वाक्यं पश्यन्तु। सम्भवतः डिसेम्बर् मासे शिमलानगरे हिमपातः इत्यादि। उपरि लिखितानि क्रियापदानि दृष्ट्वा वदन्तु यत् किं क्रियापदम् अत्र रिक्तस्थाने पूरयितुं शक्यते। वाक्ये हिमपातः इति प्रथमपुरुषे एकवचने च अस्ति। अतः भवेत् इति क्रियापदम् अपि एकवचने एव भवति। उत्तमम्। तर्हि वाक्यं भवति सम्भवतः डिसेम्बर् मासे शिमलानगरे हिमपातः भवेत् इति। अधुना अग्रिमं वाक्यं पश्यन्तु। सम्भवतः अद्य पत्रवाहकः मम धनादेशम् इत्यादि। एतेषु किं क्रियापदं रिक्तस्थाने पूरयामः? उत्तमम्। आनयेत् इति क्रियापदं रिक्तस्थाने पूरयामः। आनयनस्य सम्भावनायाः कृते आनयेत् इति क्रियापदस्य प्रयोगं कुर्मः। आनयेत् इति पदम् आ इति उपसर्गपूर्वकस्य नी इति धातोः विधिलिङ्गकारे भवति। अत्र अन्यानि रूपाणि एवं भवन्ति। प्रथमपुरुषे आनयेत्, आनयेताम्, आनयेयुः इति। मध्यमपुरुषे आनयेः, आनयेतम्, आनयेत इति। उत्तमपुरुषे च आनयेयम्, आनयेव, आनयेम इति रूपाणि भवन्ति। तृतीयं वाक्यम् अस्ति सम्भवतः वयम् अद्य प्रदर्शनीं द्रष्टुम् इत्यादि। एतेषु किं पदं रिक्तस्थाने पूरयामः? उत्तमम्। गच्छेम इति क्रियापदं रिक्तस्थाने पूरयामः। यतः अत्र प्रदर्शनीं द्रष्टुं गमनस्य सम्भावना अस्ति। तर्हि वाक्यम् एवं भवति। सम्भवतः वयम् अद्य प्रदर्शनीं द्रष्टुं गच्छेम। गम् इति धातोः विधिलिङ्गकारस्य रूपाणि वयं पूर्वमेव पठितवन्तः। अग्रिमं वाक्यम् एवं भवति। सम्भवतः मम पिता माम् अपि विदेशम् इत्यादि। अत्र नयेत् इति पदं रिक्तस्थाने पूरयामः। यतः अत्र पिताद्वारा विदेशं प्रति नयनस्य सम्भावना अस्ति। नी इति धातोः क्रियापदानि वयं पूर्वं पठितवन्तः। अन्तिमं वाक्यं भवति सम्भवतः ते परीक्षाम् उत्तीर्य व्यापारम् एव इत्यादि। अत्र सम्भावना अस्ति यत् ते परीक्षाम् उत्तीर्य व्यापारम् एव करिष्यन्ति इति। अतः कृ इति धातोः विधिलिङ्गकारस्य प्रथमपुरुषे बहुवचने कुर्युः इति क्रियापदं रिक्तस्थाने पूरयामः। कृ इति धातोः विधिलिङ्गकारस्य अन्यानि क्रियापदानि अपि पश्यन्तु। प्रथमपुरुषे कुर्यात्, कुर्याताम्, कुर्युः इति। मध्यमपुरुषे कुर्याः, कुर्यातम्, कुर्यात इति।
उत्तमपुरुषे च कुर्यां, कुर्याव, कुर्याम इति रूपाणि भवन्ति। इतोपि अनेकेषु अर्थेषु विधिलिङ्लकारः भवति। तेषु एकः अर्थः भवति यत् कार्यम् उचितं स्यात् तत्र विधिलिङ् इति। अर्थात् यत्र उचितस्य कार्यस्य निर्देशः कर्तव्यः भवति तत्र अपि विधिलिङ्लकारः भवति। उचितम् अर्थात् युक्तियुक्तम् अथवा समीचीनम्। अत्र कानिचन वाक्यानि लिखामः। भवन्तः एतानि वाक्यानि दृष्ट्वा वदन्तु यत् एतेषु वाक्येषु केषाम् उचितानां कार्याणां विषये उक्तम् अस्ति। तत्र प्रथमम् अस्ति सत्यं वदेत् इति। अस्मिन् वाक्ये वयं पश्यामः यत् सत्यं वक्तव्यम् इति उचितस्य कार्यस्य निर्देशः अस्ति। अतः वद इति धातोः विधिलिङ्लकारस्य प्रयोगं कुर्मः। वदेत् इति प्रथमपुरुषस्य एकवचने भवति। अन्यानि क्रियापदानि कथं भवन्ति इत्यपि पश्यन्तु। वदेतां, वदेयुः इति प्रथमपुरुषस्य द्विवचनं बहुवचनं च भवति। वदेः, वदेतं, वदेत इति मध्यमपुरुषस्य, वदेयं, वदेव, वदेम इति च उत्तमपुरुषस्य क्रियापदानि भवन्ति। एवमेव अग्रिमं वाक्यम् अस्ति यत् त्वं साधूनां सेवां कुर्याः इति। अस्मिन् वाक्ये कस्य उचितस्य कार्यस्य निर्देशः कृतः अस्ति? अत्र साधुजनानां सेवा कर्तव्या इति समीचीनस्य कार्यस्य निर्देशः कृतः अस्ति। अतः कृ इति धातोः विधिलिङ्लकारस्य प्रयोगं कुर्मः। कृ इति धातोः रूपाणि वयं पूर्वं पठितवन्तः। कुर्याः इति रूपं कस्मिन् पुरुषे कस्मिन् च वचने भवति? उत्तमम्। मध्यमपुरुषस्य एकवचने कुर्याः इति क्रियापदं भवति। अग्रिमं वाक्यं पश्यन्तु। उद्याने अवकरं मा क्षिपेः इति। यदि वयम् उद्याने अवकरं क्षिपामः तर्हि एतत् उचितं भवति अथवा अनुचितं भवति? अनुचितं भवति। उचितं किं भवति? यदि उद्याने अवकरं न क्षिपामः तर्हि उचितं भवति। सम्यक्। एतत् उचितं कार्यं वक्तुं क्षिप इति धातोः विधिलिङ्लकारस्य प्रयोगं कुर्मः। क्षिपेः इति क्रियापदं मध्यमपुरुषस्य एकवचने भवति। किं क्षिप इति धातोः अन्यानि क्रियापदानि वक्तुं शक्नुवन्ति वा? उत्तमम्। क्षिपेत्, क्षिपेतां, क्षिपेयुः इति प्रथमपुरुषः। क्षिपेः, क्षिपेतं, क्षिपेत इति मध्यमपुरुषः। क्षिपेयं, क्षिपेव, क्षिपेम इति च उत्तमपुरुषः भवति। अधुना अधोलिखितानि वाक्यानि ध्यानेन पश्यन्तु। एतेषु वाक्येषु केचन जनाः अवाञ्छितकार्याणि कुर्वन्ति, अर्थात् अनुचितानि कार्याणि कुर्वन्ति। भवन्तः विधिलिङ्लकारस्य प्रयोगं कृत्वा एतेषां जनानां कृते उचितं निर्देशं कुर्वन्तु। तत्र प्रथमं वाक्यम् अस्ति जनाः उच्चैः हसन्ति, उच्चैः हासः न कर्तव्यः इति। तन्निमित्तं जनाः उच्चैः हसन्ति इति वाक्ये क्रियापदात् पूर्वं न इति पदं लिखामः।
क्रियापदस्य च विधिलिङ्लकारे परिवर्तनं कुर्मः तदा वाक्यं भवति जनाः उच्चैः न हसेयुः इति। अस्मिन् वाक्ये जनाः उच्चैः न हसेयुः इति उचितस्य कार्यस्य निर्देशार्थं विधिलिङ्लकारस्य प्रयोगं कुर्मः। हस् इति धातोः अन्यानि क्रियापदानि एवं भवन्ति। हसेत्, हसेतां, हसेयुः इति प्रथमपुरुषः। हसेः, हसेतं, हसेता इति मध्यमपुरुषः। हसेयं, हसेव, हसेम इति च उत्तमपुरुषः भवति। अग्रिमं वाक्यं पठित्वा वदन्तु यत् जनाः किम् अनुचितं कार्यं कुर्वन्ति। वाक्यं भवति उद्याने जनाः धूम्रपानं कुर्वन्ति। अस्मिन् वाक्ये उद्याने धूम्रपानम् अनुचितम् अस्ति। उद्याने धूम्रपानं न कर्तव्यम् इति जनानां कृते निर्देशः कर्तव्यः अस्ति। अतः वाक्ये क्रियापदात् पूर्वं न इति पदं योजयित्वा क्रियापदस्य विधिलिङ्लकारे परिवर्तनं कुर्मः। तदा वाक्यं भवति उद्याने जनाः धूम्रपानं न कुर्युः इति। कुर्युः इति कृ इति धातोः क्रियापदं भवति इति वयं पूर्वं पठितवन्तः। अतः कृ इति धातोः उत्तमपुरुषस्य द्विवचनस्य क्रियापदं वदन्तु। उत्तमं, कुर्याव इति भवति। अग्रिमं वाक्यम् अस्ति बालकाः भोजनात् पूर्वं हस्तौ न प्रक्षालयन्ति। यदि भोजनात् पूर्वं हस्तौ न प्रक्षालयामः तर्हि एतत् स्वास्थ्यस्य कृते सम्यक् न भवति। अतः बालकानां कृते अत्र निर्देशः कर्तव्यः अस्ति यत् भोजनात् पूर्वं हस्तयोः प्रक्षालनं कर्तव्यम् इति। तन्निमित्तं वाक्ये न इति पदं मार्जयामः। क्रियापदस्य च विधिलिङ्लकारे परिवर्तनं कुर्मः। वाक्यम् एवं भवति बालकाः भोजनात् पूर्वं हस्तौ प्रक्षालयेयुः इति। प्रक्षालयेयुः इति प्र उपसर्गपूर्वकस्य क्षल् इति धातोः क्रियापदं भवति। अत्र अन्यानि अपि विधिलिङ्लकारस्य क्रियापदानि पश्यामः। प्रक्षालयेत्, प्रक्षालयेतां, प्रक्षालयेयुः इति प्रथमपुरुषः। प्रक्षालयेः, प्रक्षालयेतं, प्रक्षालयेत इति मध्यमपुरुषः। प्रक्षालयेयं, प्रक्षालयेव, प्रक्षालयेम इति च उत्तमपुरुषः भवति। छात्राः कक्षं न अलङ्कुर्वन्ति इति अग्रिमं वाक्यम् अस्ति। न अलङ्कुर्वन्ति अर्थात् प्रकोष्ठस्य सज्जताम् अथवा स्वच्छतां न कुर्वन्ति। यदि प्रकोष्ठे स्वच्छता न भवति तर्हि प्रकोष्ठः समीचीनतया न दृश्यते। अस्वच्छं स्थलम् आरोग्यस्य कृते हानिप्रदं भवति। अतः सर्वदा कक्षस्य अलङ्करणं कर्तव्यम् इति छात्राणां कृते निर्देशः दातव्यः अस्ति। तन्निमित्तं वाक्यस्य न इति पदम् अपसारयामः। अलङ्कुर्वन्ति इति क्रियापदस्य च विधिलिङ्लकारे परिवर्तनं कुर्मः। छात्राः कक्षम् अलङ्कुर्युः इति वाक्यं भवति। अलङ्कुर्युः इत्यत्र कृ इत्येव धातुः भवति। परन्तु
अत्र कृ इति धातोः पूर्वम् अलम् इति उपपदं भवति। कृ इति धातोः विधिलिङ्लकारस्य सर्वाणि क्रियापदानि वयं पूर्वं पठितवन्तः। मात्रम् अलम् इति पदं सर्वत्र योजनीयम्। योजयित्वा पुनः एकवारं सर्वाणि रूपाणि वदन्तु। उत्तमम्। प्रथमे पुरुषे अलङ्कुर्यात्, अलङ्कुर्याताम्, अलङ्कुर्युः इति। मध्यमपुरुषे अलङ्कुर्याः, अलङ्कुर्यातम्, अलङ्कुर्यात इति। उत्तमपुरुषे च अलङ्कुर्याम्, अलङ्कुर्याव, अलङ्कुर्याम इति रूपाणि भवन्ति। अग्रिमं वाक्यं भवति पुस्तकालये छात्राः वार्तालापं कुर्वन्ति। पुस्तकालये वार्तालापः न कर्तव्यः इति छात्राणां कृते निर्देशः दातव्यः अस्ति। अतः वाक्ये न इति पदं योजयित्वा क्रियापदस्य विधिलिङ्लकारे परिवर्तनं कुर्मः। तदा वाक्यं भवति पुस्तकालये छात्राः वार्तालापं न कुर्युः इति। एवमेव अन्तिमं वाक्यं भवति शिशवः वाटिकायां पुष्पाणि त्रोटयन्ति। पुष्पाणां त्रोटनं न कर्तव्यम् इति शिशूनां कृते निर्देशः कर्तव्यः अस्ति। अतः वाक्ये न इति पदं योजयित्वा क्रियापदस्य विधिलिङ्लकारे परिवर्तनं कुर्मः। तदा वाक्यं भवति शिशवः वाटिकायां पुष्पाणि न त्रोटयेयुः इति। त्रुट् इति धातोः अन्यानि क्रियापदानि पश्यन्तु। प्रथमपुरुषे त्रोटयेत्, त्रोटयेताम्, त्रोटयेयुः इति। मध्यमपुरुषे त्रोटयेः, त्रोटयेतम्, त्रोटयेत इति। उत्तमपुरुषे च त्रोटयेयम्, त्रोटयेव, त्रोटयेम इति रूपाणि भवन्ति। एवं प्रकारेण विभिन्नेषु अर्थेषु विधिलिङ्लकारस्य प्रयोगः भवति। अन्यान् विधिलिङ्प्रयोगान् वयम् अग्रिमे भागे पठिष्यामः। एतावता दशमपाठस्य प्रथमः भागः अत्र समाप्तः भवति। मिलामः अग्रिमे भागे। धन्यवादः।